ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। इदानीं परिभाषेन्दुशेखरे अंतरंगानपि विधीन् बहिरंगो लुग्बाधते इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः गोमत्प्रियः इत्यत्र नुमापत्तिप्रदर्शनम्, परिभाषायाः ज्ञापकं प्रत्ययोत्तरपदयोश्च इति सूत्रम् इति निरूपणम्, मपर्यन्तानुवृत्तिसहितं सूत्रं ज्ञापकमिति ग्रंथकर्तुः आशय निरूपणम्, युष्मदादिभ्यः हलन्तेभ्यश्च आचारक्विप् न भवति इति प्रदर्शनम्, उत्सर्गसमानदेशाः अपवादाः इति न्यायप्रदर्शनम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वम् असिद्धं बहिरंगमंतरंगे इति परिभाषायाः अपवादभूतायाः नाजानन्तर्ये बहिष्त्वप्रक्लुप्तिः इति परिभाषायाः विचारः कृतः। सा च परिभाषा जातबहिरंगस्यैव असिद्धत्व अभावबोधिका इति निरूपितम्। अंतरंग परिभाषायाः अनित्यत्वेनैव सिद्धौ परिभाषा नाजानन्तर्ये बहिष्टप्रक्लुप्तिः इति परिभाषा न स्वीकर्तव्या इत्यपि तत्र निरूपितम्। षत्वतुकोरसिद्धः इति सूत्रस्थ तुग्रहणेन नाजानन्तर्ये बहिष्टप्रक्लुप्तिः इति परिभाषायाः ज्ञापनापेक्षया अंतरंग परिभाषायाः अनित्यत्वमेव वरम्, एषा भाष्य असम्मता च इति एते विचाराः पूर्वं निरूपिताः। सम्प्रति असिद्धं बहिरंगमंतरंगे इति परिभाषायाः अपवादभूतायाः अंतरंगानपि विधीन् बहिरंगो लुग्बाधते इति परिभाषायाः विचारः आरभ्यते। तत्र अवतरणग्रन्थः एवमस्ति। नन्वेवं गोमत्प्रीत्यादौ अंतरंगत्वात् हल्यादिना लोपे नुमादयस्युः इति। गोमत्प्रियः इति रूपम् अस्माकं कृते अभिलेषितम् अस्ति। गोमत्प्रियः इति रूपसिद्धिः कथम् इति इदानीं विचारयामः। गावः अस्य सन्ति इत्यर्थे गोशब्दात् मतु प्रत्ययः तदस्त्यास्त्यस्मिन्निति मतुपु इत्यनेन मतु प्रत्ययः, मतु प्रत्यये सति गोमत् इति भवति। तस्य तद्धितान्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्यये प्रथमा विभक्तौ एकवचने सुप्रत्यये गोमत् सु इत्यवस्थायां मतु प्रत्ययः उगित्, अतः उगिदचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमे, अनन्तरं हल्यादिना सुलोपे संयोगान्तलोपे उगिदचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमे गोमान् इति रूपं भवति। गोमान् गोमन्तौ गोमन्तः एवं नीचारूपाणि भवन्ति। इदानीं गोमान् प्रियः यस्य सः इति बहुव्रीहि समासः। बहुव्रीहि समासस्य लौकिकविग्रहवाक्यं तथा भवति। अलौकिकविग्रहवाक्यं परिशीलयामश्चेत् गोमत् सुप्रियासु इति भवति। इदानीं गोमत् सुप्रियासु इत्यत्र बहुव्रीहि समासे समासस्य
कृतद्धिः समासाश्च इत्यनेन प्रातिपदिकसंज्ञायां तत्र विद्यमानयोः उभयोः सुप्रत्यययोः सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् धात्ववयव प्रातिपदिकावयव सुपः लुक् भवति इत्यनेन लुकि गोमत् प्रिया विशिष्टात् सुप्रत्यये ऋत्वे विसर्गे गोमत्प्रियः इति रूपं भवति। इदानीम् अत्र चर्चा गोमत् सुप्रियासु इत्यवस्थायां सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति। गोमत् सु इत्यत्र गोमत् इति हलन्तमस्ति, हलन्तात् परत्वेन सु अस्ति, अतः हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हलु। हलन्तात् परं दीर्घौ यो ज्ञापौ तदन्ताच्च परं सूतीसि इत्येतदपृक्तं हल्लुप्यते इत्यर्थकेन प्रकृते हलन्तात् परत्वेन अपृक्तसु अस्ति। सु इति केवलं प्रदर्शनं सुप्रत्ययः कृतः इत्याशयेन, वस्तुतः तत्र उकारस्य उपदेशे जनुनासिकी इति इत्यनेन इत्संज्ञा भवति, अतः अपृक्तये काल् प्रत्ययः इति केवलं सु इत्येव तत्र प्रत्ययः अपृक्तं भवति, अतः तस्य हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हलु इत्यनेन सुलोपः प्राप्नोति। सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् पदद्वय सम्बन्धी समासाश्रितत्वेन लुक् बहिरङ्गः भवति। हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हलु इति सूत्रेण विधीयमानः लुक् केवलं हलन्तात् परत्वेन सु अस्ति चेत् लोपः भवति इति कथनात् अयं च लुक् अन्तरङ्गः भवति। इदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा अत्र प्रवर्तते। परिभाषा प्रवर्तते चेत् इदानीं हल्याभ्यो दीर्घात् श्रुतिस्य पृक्तं हलु इत्यनेन अत्र गोमत् इत्यत्र गोमत् इत्यस्मात् परत्वेन विद्यमानस्य सुप्रत्ययस्य हल्यादिना लोपे भवतु। हल्यादिना लोपेपि गोमत्प्रियः इत्येव रूपं भवति इति न मन्तव्यं। यद्यपि लुग् वा भवतु लोपो वा भवतु प्रत्ययस्य आदर्शनमेव, परं शास्त्रे तु किञ्चित् वैलक्षण्यमस्ति। यदि लोपः भवति चेत् तदानीं प्रत्ययलक्षणं प्रवर्तते, प्रत्ययलक्षणं प्रवर्तते चेत् तन्निमित्तानि कार्याणि भवन्ति। यदि लुक् चेत् तदानीं प्रत्ययस्य लुक्स्लु लुपः इत्यनेन प्रत्ययस्य आदर्शनम् एव लुक् स्लु लुप् शब्दैः बोध्यते। परं यदि लुक् भवति चेत् तदानीं न लुमताङ्गस्य, लुमता शब्देन लुप्ते तन्निमित्तम् अङ्गकार्यं न स्यात् इत्यनेन प्रत्ययलक्षणप्रतिषेधः अस्ति। यदि बाह्यानां कृते लुग्वा भवतु लोपो वा भवतु प्रत्ययस्य आदर्शनमेव, परन्तु वैयाकरणानां निकाये लोपश्चेत् प्रत्ययलक्षणेन कार्याणि भवन्ति, लुक् चेत् प्रत्ययलक्षण अङ्गकार्यं तत्र प्रत्ययलक्षणेन निषिद्धमस्ति। अतः प्रकृते अत्र यदि कदाचित् लोपः भवति चेत् हल्यादिना अन्तरङ्गत्वात् हल्यादिलोपः अत्र प्रवर्तते चेत् तदानीं सुप्रत्ययस्य प्रत्ययलक्षणेन आनयने सति उगितचां सर्वनामस्थाने अधातोः, अधातोः उगितः न लोपिनः अंचितेश्च नुमागमः स्यात् असम्बुद्धौ सर्वनामस्थाने परे इति कथनात् अत्र इदानीं उगितचां सर्वनामस्थाने अधातोः इत्यनेन नुमागमः प्राप्नोति। तथा चेत् गोमत्प्रियः इति रूपं न भवति, अन्यथा रूपम् अनिष्टं रूपं स्यात्। अतः तदर्थम् एषा परिभाषा शास्त्रकारैः स्वीकृता अस्ति। अन्तरङ्गानपि विधीन् बहिरङ्गो लुग् बाधते इति।
అంతరంగాన్ విధీన్ బహిరంగో లుక్ బాధతే ఇది పరిభాషాయాः స్వరూపం. యది కదాచిత్ అంతరంగం కార్యం కిమపి ప్రాప్నోతి తదనంతరం లుక్ ప్రాప్నోతి తదనీం అంతరంగం కార్యం కర్తవ్యం వా అథవా లుక్ కర్తవ్యం వా బహిరంగమపి లుక్ కర్తవ్యం వా ఇది చేత్ అనయా పరిభాషయా అంతరంగం విధిం బాధిత్వా బహిరంగః లుక్ ప్రబలః భవతి బహిరంగోపి లుక్ ప్రబలః భవతి ఇది బోధయతి. బోధితే సతి కిం భవతి ఇదానీం అత్ర గోమత్ప్రియः ఇత్యత్ర యద్యపి లుక్ ప్రాప్నోతి లోపः अपि प्राप्नोति अनयोः मध्ये यद्यपि लोपः अंतरंगः अस्ति तथापि अंतरंगं विधिं बाधित्वा बहिरंगः लुक् प्रवर्तते. अतः सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् तत्र भवति. लुक् भवति चेत् प्रत्ययलक्षणं नास्ति इति पूर्वमेव उक्तं. प्रत्ययलक्षण अभावात् अत्र नुमागमः न भवति. तदानीं गोमत्प्रियः इति इष्टं रूपं सिद्ध्यति. एवञ्च गोमत्प्रियः इति रूपसिद्धिः अस्याः परिभाषायाः प्रयोजनम्. इतः परं परिभाषायाः ज्ञापकं किम् इति ज्ञापकविषये किञ्चित् चिन्तनं कुर्मः. अस्याः परिभाषायाः ज्ञापकमस्ति मपर्यन्तस्य इत्यनुवृत्तिसहितं प्रत्ययोत्तरपदयोश्च इति सूत्रं. मपर्यन्तस्य इत्यधिकारे प्रत्ययोत्तरपदयोश्च इति सूत्रमस्ति. तच्च सूत्रम् अस्याः परिभाषायाः ज्ञापकं भवति. प्रत्ययोत्तरपदयोश्च इति सूत्रेण किं विधीयते इति चेत् प्रत्यये उत्तरपदे च परतः युष्मदश्मदोः मपर्यन्तस्य त्वमौ भवतः इति. प्रत्यये उत्तरपदे च परतः युष्मदश्मदोः मपर्यन्तस्य त्वमौ आदेशौ अनेन सूत्रेण विधीयेते. उदाहरणं किञ्चित् परिशीलयामः. त्वया कृतं त्वत्कृतं त्वया कृतं त्वत्कृतं एवमेव मया कृतं मत्कृतम् इति. अत्र युष्मद् टा तृतीया समासः कृतः तृतीया तत्पुरुषसमासः कृतः. अतः युष्मद् टा कृता सु इति अलौकिकविग्रहे समासे सुपोधातु प्रातिपदिकयोः इत्यनेन उभयोः सुप्रत्ययो टा इत्यस्य सु इत्यस्य उभयोः सुपोः लुक्. तदानीं युष्मच्छब्द अवयवस्य मपर्यन्तभागस्य युष्मु इत्यस्य त्वा इत्यादेशः. तथा चेत् त्वा अद् कृतम् इति स्थिते अतो गुणे इत्यनेन पररूपे त्वत् कृतं त्वत्कृतम् इति रूपं भवति. युष्मद् टा कृतासु इत्यवस्थायां त्वादेशः प्राप्नोति लुक् प्राप्नोति. सुपोधातु प्रातिपदिकयोः इत्यनेन लुक् प्राप्नोति. त्वमावेकवचने इत्यनेन त्वादेशः प्राप्नोति. तदानीं त्वादेशः अन्तरङ्गः भवति. अन्तरङ्गत्वात् त्वमावेकवचने इत्यनेन त्वादेशे सति त्वत्कृतम् इति रूपं सिद्ध्यत्येव. लुक् तु पदद्वयसम्बन्धिवर्णद्वयापेक्षत्वेन बहिरङ्गं यथा गोमत्प्रियः इत्यत्र बहिरङ्गं भवति तद्वत् लुक् बहिरङ्गः भवति. अतः इदानीं त्वमावेकवचने इति इत्यनेन त्वादेशे त्वत्कृतम् इति रूपं सिद्ध्यत्येव. एवं रीत्या रूपस्य सिद्धौ प्रत्ययोत्तरपदयोश्च इति सूत्रं व्यर्थं. तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति. ज्ञापितायां तु किं भवति?
अंतरंगे त्वमावेकवचने इति एकवचनप्रत्ययनिमित्तके त्वादेशे कर्तव्ये तं बाधित्वा बहिरंगस्य सुपोधातुप्रातिपदिकयोः इति लुकः प्रवृत्त्या लुकि च प्रत्ययलक्षण अप्रवृत्त्या त्वमावेकवचने इत्यनेन त्वादेशः अत्र न प्राप्नोति विभक्तिपरकत्वाभावात्। तत्र त्वादेश संपादनार्थं कृतं प्रत्ययोत्तरपदयोश्च इति सूत्रं स्वांसे चरितार्थं। लुकः बहिरंगत्वञ्च पदद्वयसापेक्ष समासापेक्षितत्वेन त्वादेशस्य अंतरंगत्वञ्च पूर्वपदमात्रापेक्षितत्वेन इति मंतव्यम्। इदानीं प्रत्ययोत्तरपदयोश्च इति सूत्रस्य वैयर्थ्यम् उक्त्वा ज्ञापकत्वम् उक्तं, परन्तु प्रत्ययोत्तरपदयोश्च इति सूत्रस्य चारितार्थ्यम् अस्ति इति चारितार्थ्यं प्रदर्श्यते। प्रत्ययोत्तरपदयोश्च इति सूत्रं प्रकृतपरिभाषायाः ज्ञापकं भवति इति पूर्वमुक्तं। तद् अधुना विघटयितुं तत्सूत्रस्य फलान्तरं दर्शयितुं प्रयत्यते। तथा हि त्वमिव आचरति त्वदति, अहमिव आचरति मदति, त्वाम् आचष्टे त्वादयति, माम् आचष्टे मादयति इत्यादि स्थलेषु प्रत्ययोत्तरपदयोश्च इति सूत्रस्य चारितार्थ्यम् अस्ति इति पूर्वपक्षी वदति। तस्य आशयः एवमस्ति, त्वमिव आचरति इति विग्रहे सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः इत्यनेन क्विप्रत्ययः, क्विप्रत्ययः सर्वलोपि प्रत्ययः। अतः सर्वलोपितेन अनुबन्धादीनाम् अपहारे अत्र एकवचनपरकत्वस्य वक्तुं शक्यत्वेन तन्निमित्तकतया त्वमावेकवचने इति सूत्रप्रवृत्तिः। एवञ्च त्वादेशे सम्पादनार्थं सूत्रस्य प्रवृत्तिः न भवति। तत्र त्वादेश सम्पादनार्थं प्रत्ययोत्तरपदयोश्च इति सूत्रं चरितार्थम्। अतः सूत्रस्य वैयर्थ्यं नास्ति। एवमेव अहमिव आचरति इति विग्रहे अत्रापि सर्वप्रातिपदिकेभ्यः क्विब्वा वक्तव्यः इत्यनेन क्विपि तस्य सर्वलोपित्वेन अपहारे अत्रापि एकवचनपरकत्वस्य वक्तुम् अशक्यत्वेन, एकवचनपरकत्वं नास्ति, एकवचनपरकत्व अभावात् अत्र विभक्तिनिमित्तकतया त्वमावेकवचने इति सूत्रं न प्रवर्तते। अतः तत्र इदानीं त्वमयोः साधनार्थं प्रत्ययोत्तरपदयोश्च इति सूत्रम् आवश्यकम्। एवं प्रत्ययोत्तरपदयोश्च इति सूत्रस्य सति प्रयोजने कथं ज्ञापकत्वम्? अतः ज्ञापकत्वं वक्तुं न शक्यते इति। तत्र एवमुच्यते, भवदुक्तम् अयुक्तं। कारणं प्रत्ययोत्तरपदयोश्च इति सूत्रम् अंतरंगानविधीन् बहिरंगो लुग्बाधते इति परिभाषायाः ज्ञापकं भवति इति भाष्यकारेण उक्तम्। अतः भाष्यकारेण कथनात् युष्मदादिभ्यः आचारक्विप्रत्ययेव न भवति। युष्मदादिभ्यः आचारक्विपः अनभिधानं बोध्यम्। अन्यथा प्रत्ययोत्तरपदयोश्च इति सूत्रस्य ईदृशस्थले चरितार्थत्वेन ज्ञापकत्वोक्तिः भाष्यकृतः असङ्गतः स्यात्। न केवलं युष्मदादिभ्य एव न, हलन्तेभ्यः आचारक्विपु न भवति इति इदानीं प्रदर्श्यते। इदानीं प्रत्ययोत्तरपदयोश्च इति सम्पूर्णसूत्रस्य ज्ञापकत्वं निराकर्तुं शक्यते। यतः तव ममादि आदेशविधायक बाधकसूत्राणां बाधनाय सूत्रस्य आवश्यकता पूर्वं प्रदर्शिता। ग्रन्थकर्तुः नागेशस्य आशयः एवं भवति,
మపర్యంతానువృత్తి సహిత సంపూర్ణ సూత్రస్యైవ జ్ఞాపకత్వం ఇది. న కేవలం యుష్మదాదిభ్య ఏవ సర్వేభ్యః హలంతేభ్యః ప్రాతిపదికేభ్యః క్విప్రత్యయేవ న ఉత్పద్యతే ఇది వక్తవ్యం ఇది. అత్ర చ ప్రమాణం భవతి హ్రస్వనద్యాపో నటు ఇది సూత్రస్థం భాష్యం. తత్ర హి అథాస్య కస్మాన్న భవతి ఇత్యాదిన కాస్ ప్రత్యయాదామమంత్రే లిటి ఇది సూత్రవిహితస్య ఆమః నుడాగమః ప్రాప్నోతి ఇది ఆశంక్య తత్ర ఆమ అమంత్ర ఇది ఛేదేన తస్య అకారరూప అనుబంధేన ఆమః అకారానుబంధకత్వం ప్రకల్ప్య నిరనుబంధకగ్రహణే న సానుబంధకస్య ఇది పరిభాషయా అస్య ఆమః సానుబంధకత్వేన అగ్రహణం. హ్రస్వనజ్జాపోనుటు ఇత్యత్ర ఆమ్ ఇత్యనేన అగ్రహణం ఇది నిర్ణీతం. ఆమః మకారస్య హలంత్యం ఇది ఇత్సంజ్ఞావారణార్థమపి అకారానుబంధః ఆవశ్యకः ఇది. యది ఆమః మకారస్య ఇత్సంజ్ఞా స్యాత్ తదా అయం మిత్ భవతి. తథా సతి మిదచోంత్యాత్ పరః ఇత్యనేన అంత్యాదిచః పరత్వేన భవతి. ప్రత్యయః పరశ్చ అనయోః ఇదం సూత్రం బాధకం భవతి. మిదచోంత్యాత్ పరః ఇది సూత్రం. అతః అంత్యాదిచః పర ఏవ భవిష్యతి. తథా చేత్ ఆం విధానం వ్యర్థం భవతి. తథా హి ఉచ్యతే. కాస్ ధాతోః ఆం ప్రత్యయే ఆమః మిత్వేన కకారోత్తరవర్తి ఆకారాత్ పరత్వేన ప్రవృత్తౌ కా ఆస్ ఇది స్థితే సవర్ణదీర్ఘే కాస్ ఇత్యేవ భవతి. తథా చ ఆమి ఆమి తదభావేపి కాస్ ఇత్యేవ రూపం భవతి. అతః ఆం విధానే కిం ప్రయోజనం. ఏవమేవ గోపాయ ఇది ఆయప్రత్యయాంతాత్ ఆం ప్రత్యయే ప్రత్యయః పరశ్చ ఇత్యనుసారేణ వా భవతు మిదచోంత్యాత్ పరః ఇత్యనేన వా భవతు గోపాయ ఆ ఇతి స్థితే సవర్ణదీర్ఘే రూపం సమానమేవ భవతి. అతః ఆం ఇది మకారోచ్చారణే ఫలభేద అభావేన తత్సామర్థ్యాదేవ మకారస్య ఇత్సంజ్ఞా న భవిష్యతి. తదర్థం అకారానుబంధః నావశ్యకః ఇత్యుక్తం. యది హలంత ప్రాతిపదికేభ్యః క్విప్రత్యయః ఉత్పద్యేత తర్హి త్వమివ ఆచరతి ఇత్యర్థే యుష్మచ్చబ్దాత్ ఆచారార్థే క్విపి కృదంతత్వేన ప్రాతిపదిక సంజ్ఞా భవతి. ప్రాతిపదిక సంజ్ఞాయాం తస్య షష్ఠీ బహువచనే ఆం ప్రత్యయే పరశ్చ ఇత్యనేన పరః కృతః కృతశ్చేత్ యుష్మద్ ఆం ఇతి. ఆమః మిత్వే మిదచోంత్యాత్ పరః ఇత్యనేన అంత్యాదిచః పరత్వేన ప్రవృత్తౌ యుష్మ ఆద్ ఇది జాతే సవర్ణదీర్ఘే యుష్మాద్ ఇది భవతి. మిత్వాభావే యుష్మద్ ఇది భవతి. ఇత్థం ఫలభేద సత్వాత్ మకారోచ్చారణే ఫలభేదః నాస్తి ఇది కథం భాష్యకారः వదతి. అతః అనేన భాష్యేణ హలంతేభ్యః ప్రాతిపదికేభ్యః క్విప్ నోత్పద్యతే ఇది నిశ్చీయతే. ఇదానీం మపర్యంతానువృత్తేః చారితార్థ్యం ప్రదర్శ్యతే. మపర్యంతానువృత్తిసహితస్య ప్రత్యయోత్తరపదయోశ్చ ఇది సూత్రం అస్యాః పరిభాషాయాः జ్ఞాపకం ఇది భాష్యకారాదిభిः నిర్ణీతత్వేన ఏకార్థకాభ్యాం యుష్మదస్మచ్చబ్దాభ్యాం ప్రాతిపదిక ప్రకృతిక నిచః అపి అనభిధానం కల్ప్యతే ఇది గ్రంథకర్త వదతి. తేషాం అయమాశయః. త్వాం ఆచష్టే మాం ఆచష్టే ఇత్యర్థే యుష్మద్ అమ్ము నిచ్ ఏవమేవ అస్మద్ అమ్ము నిచ్. తదనీం నిజంతస్య సనాద్యంతాధాతవః ఇత్యనేన ధాతుసంజ్ఞాయాం తదవయవసుపః అమః సుపోధాతు ప్రాతిపదికయోః ఇత్యనేన లుకి మపర్యంతస్య నిచ్ ప్రత్యయపరకత్వేన
प्रत्ययोत्तरपदयोश्च इति सूत्रेण त्वादेशे मादेशे च त्वा अद् निच् मा अद् निच् इ निच् नाम इ इति जाते अतो गुणे इच्छनेन पररूपे त्वद् इ मद् इ इदानीम् अत उपधायाः इच्छनेन उपधावृद्धौ त्वादि मादि इति भवति। ततः लटि प्रथमपुरुष एकवचने तिपि षड्विकरणे त्वादि आ ति मादि आ ति इति स्थिते गुणे त्वादे आति अयादेशे त्वादयति मादयति इति रूपे भवतः। अत्र त्वमावेकवचने इच्छनेन वक्तुं न शक्यते प्रत्ययपरकत्वाभावात् तेन सूत्रेण त्वमौ न प्राप्नुतः। अतः अत्र आदेशविधानार्थं प्रत्ययग्रहणम् आवश्यकं। सति प्रयोजने तस्य ज्ञापकत्वं कथं वदति भाष्यकारः? अतः अनेन भाष्येण पूर्वोक्तकल्पना भाष्याभिमता न इति प्रतीयते इति। एवमेव तव पुत्रः त्वत्पुत्रः इति षष्ठीसमासः, मम पुत्रः मत्पुत्रः अत्रापि षष्ठीसमासः। अत्र उभयत्रापि युष्मद् ङस् पुत्रासु इति अलौकिकविग्रहवाक्यं भवति। एवमेव मत्पुत्रः इत्यत्र अस्मद् ङस् पुत्रासु इति अलौकिकविग्रहवाक्यं भवति। अत्र उभयत्रापि मपर्यन्तस्य युष्मच्छब्दस्य त्वमावेकवचने इत्यनेन त्वादेशः प्राप्नोति। त्वादेशं बाधित्वा तव ममौ ङसि इति सूत्रेण युष्मच्छब्दस्य तवादेशः अस्मच्छब्दस्य ममादेशश्च प्राप्नोति। तयोः बाधित्वा पुनः मपर्यन्तस्य त्वादेशविधानार्थम् अत्र सूत्रे मपर्यन्तानुवृत्तेः आवश्यकत्वेन तस्य वैयर्थ्यकथनं ज्ञापकत्वञ्च कथं संगच्छते इति चेत् अतः मपर्यन्तानुवृत्तेः ज्ञापकत्वं वक्तुं वैयर्थ्यं नास्ति खलु, ज्ञापकत्वं कथं वक्तुं शक्यते इति चेत् उच्यते उत्सर्गसमानदेशाः अपवादाः इति कश्चित् न्यायः शास्त्रे अस्ति। तेन न्यायेन सामान्यसूत्रस्य यः देशः स एव देशः विशेषसूत्रस्यापि इति बोध्यते। यथा कर्मण्यन् आतोनुपसर्गेकः इति। अतः प्रकृते मपर्यन्तस्यैव त्वमयोः प्राप्तौ मपर्यन्तानुवृत्तिः व्यर्था सति परिभाषां ज्ञापयत्येव। अतः मपर्यन्तानुवृत्तिसहितं प्रत्ययोत्तरपदयोश्च इति सूत्रं परिभाषायाः ज्ञापकम् इत्येव भाष्यकाराणाम् आशयः। उत्सर्गसमानदेशाः अपवादाः इति न्यायस्वरूपं किञ्चित् परिशीलयामः। उत्सर्गसमानदेशाः अपवादाः इत्यत्र विद्यमान उत्सर्गपदं सामान्यशास्त्रपरम्, अपवादः नाम विशेषसूत्रम्। उत्सर्ग अपवाद इति शास्त्रे व्यवहारः वर्तते। सामान्यसूत्रस्य यः देशः स एव देशः विशेषसूत्रस्यापि इति अनेन न्यायेन बोध्यते। धातोः परत्वेन उत्सर्गः अण्प्रत्ययः कर्मण्यन् इत्यनेन प्राप्नोति। तथैव अपवादसूत्रेण आतोनुपसर्गेकः इति कप्रत्ययः परत्वेनैव प्राप्नोति। एवमेव वृद्धिगुणावपि समानवर्णयोरेव प्रवृत्तिः। एवं रीत्या उत्सर्गसमानदेशा अपवादाः इति न्यायः शास्त्रे स्वीक्रियते। क्वचित् स्थलेषु अयं न्यायः व्यभिचरितः। यथा शेप् श्नम्, शेप् प्रत्ययः से अपवादभूतः अस्ति श्नम् प्रत्ययः। अकच् प्रत्ययस्य कप्रत्ययस्य अपवादभूतः अस्ति अकच् प्रत्ययः।
कल्पप्रत्ययस्य अपवादभूतः प्रत्ययः अस्ति बहुच् प्रत्ययः। शप्रत्ययस्य अपवादभूतः स्यन् प्रत्ययः स्नेम् मित्, अतः मित्वात् शप्रत्ययः परत्वेन आगच्छति, स्नेम् तथा नागच्छति। शपु धातोः परत्वेन प्रवर्तते, स्नेम् तु मित्वाद् अन्त्याद् च परत्वेन प्रवर्तते। यत्र स्थाने उत्सर्गः तत्र स्थाने अपवादः इति न्यायः अत्र व्यभिचरितः। एवमेव अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति अकच् अपवादप्रत्ययः, स्वार्थिकः कप्रत्ययः उत्सर्गः, अकच् टेः प्राक् भवति, कः प्रत्ययपरत्वेन भवति। कः नाम कप्रत्ययः, प्रत्ययः परश्चैच्छनेन परत्वेन भवति। अत्रापि समानदेशत्वम् उभयोः शास्त्रयोः नास्ति। इत्थमेव ईषदसमाप्तौ कल्पब्देश्य देशीयरः इति विहितः कल्पप्रत्ययः उत्सर्गः, तस्य अपवादः अस्ति विभाषासुपो बहुच् पुरस्तात्तु इति विहितः बहुच् प्रत्ययः। कल्पपु प्रत्ययः परत्वेन भवति, बहुच् पूर्वं भवति। अतः अत्रापि उत्सर्गसमानदेशाः अपवादाः इति न्यायः व्यभिचरितः। तादृशं व्यभिचरितं न्यायं स्वीकृत्य अत्र कथम् अपर्यन्तानुवृत्तिसहितस्य प्रत्ययोत्तरपदयोश्च इति सूत्रस्य ज्ञापकत्वं वक्तुं शक्यते इति आक्षेपः अत्र उत्पन्नः। अस्तु, भवदुक्तरीत्या क्वचित् स्थलेषु स च न्यायः व्यभिचरितः। तत्र कारणम् एवमस्ति, तत्तत् सूत्रेषु विद्यमानानि चिह्नानि पदानि च। यथा शबपवादे स्नेमि मित्वं वर्तते, अतः मित्वात् मिदचोन्त्यात् परः इति सूत्रप्रवृत्या अन्त्यादजः परः भवति। कापवादे अगज्विधायके सूत्रे प्राक्टेः इति कथनात् तत्र टेः पूर्वं भवति। अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति कथनात् टेः पूर्वं भवति। एवमेव कल्पबपवादः बहुज्विधायके सूत्रे पुरस्तात्तु विभाषासुपो बहुच् पुरस्तात्तु इति पुरस्तात्तु इति ग्रहणात् पूर्वं प्रवर्तते। इत्थं सूत्रेषु विशिष्य वचनानां विद्यमानत्वेन तथा प्रवर्तन्ते। अतः एतान् अंशान् स्वीकृत्य अयं न्यायः व्यभिचरितः इति न वक्तव्यम्। एतदतिरिक्तेषु स्थलेषु निश्शङ्कम् अयं न्यायः प्रवर्तते। अतः अनेन न्यायेन मपर्यन्तानुवृत्तिसहितस्य प्रत्ययोत्तरपदयोश्च इति सूत्रस्य ज्ञापकत्वं वक्तुं शक्यते। किञ्च उत्सर्गसमानदेशाः अपवादाः इति न्यायः शास्त्रे पूर्वोक्तेषु स्थलेषु यत्र यत्र विशिष्य वचनानि सन्ति तादृशानि स्थलानि विहाय अन्यत्र सर्वत्रापि उत्सर्गसमानदेशापवादा इति न्यायः स्वीक्रियते। अत एव तस्मिन्नणि च युष्माकास्माकौ इति सूत्रेण युष्माक अस्माक इत्यादेशविधानं संगच्छते। युवयोः अयं युष्माकम् अयम् इति वा अर्थे युष्मदस्मदोरन्यतरस्यां खञ्च इति सूत्रेण अण् प्रत्ययः। अण् प्रत्यये तथितान्तत्वेन शुपः लुक् लुकिषति युष्मद् आ इति स्थिते तस्मिन्नणि च युष्माकास्माकौ इत्यादि सूत्रेण युष्मद् इत्यस्य युष्माक इत्यादेशे आदिवृत्तौ यस्येति लोपे यौष्माकः इति भवति। खै प्रत्ययेपि युष्माकादेशे खस्य आयने ईनि ययः पठ गच घां प्रत्ययादीनाम् इत्यनेन ईनादेशे यौष्माकीनः इति च रूपं भवति। उत्सर्गसमानदेशापवादाः इति न्यायः नात्र स्वीक्रियते। स्वीक्रियेत यदि उत्सर्गसमानदेशापवादा इति न्यायः नात्र स्वीक्रियेत तदा
अनेन सूत्रेण युष्माकादेशविधानं नावश्यकम्। आकङ् इति आकङ्आदेशविधानमेव कर्तुं शक्यते। युष्मद् आ इति स्थिते, युष्मद् आ नाम अण्प्रत्यये सति युष्मद् आ इति स्थिते आकङ्आदेशमेव भवतु, आकङ्आदेशे एव भवतु। आकङ् ङित्, ङित्वेन ङिच्च इत्यनेन अन्तादेशत्वेन दकारस्य स्थाने भवति। तदानीं युष्मा आक आ इति जाते आदि सवर्णदीर्घे आदिवृद्धौ यस्य इति लोपे यौष्माकः इति रूपं भवत्येव। एवं रीत्या आकङ्आदेशेनैव सिद्धौ संपूर्णविधानं युष्माक अस्माकादेशविधानं व्यर्थं। विशिष्टविधानं व्यर्थीभूय उत्सर्गसमानदेशाः अपवादाः इति न्यायः शास्त्रे स्वीक्रियते इति ज्ञापयति। तेन तवकममकावेकवचने इति सूत्रेण एकार्थवाचिनोः युष्मदस्मदोः तवक ममक इत्यादेशौ विहितौ, तौ च आदेशौ एतयोः अपवादभूतौ। अतः उत्सर्गसमानदेशा अपवादाः इति न्यायेन आकङ् विधाने उत्सर्गशास्त्रवत् तवकममकाविति अपवादेनापि अन्त्यवर्णस्यैव तवकादेशप्रसक्त्या अनिष्टं रूपं स्यात्। अतः उत्सर्गसमानदेशाः अपवादाः इति न्यायस्य शास्त्रे अस्वीकारे तव अयम् इत्यर्थे तावकः तावकीनः इत्यत्र अनेकाल्त्वात् संपूर्णयोः युष्मदस्मच्छब्दयोः तवकममकादेश प्राप्त्या तस्मिन्ननुच युष्माकास्माकौ इति युष्माक अस्माकादेशौ निष्प्रयोजनौ स्याताम्। एकस्य अनेक कार्यरूपे विरोधे सत्येव बाधकत्वम् इति वार्तिककृत् अभिप्रैति। अत्र बाधकत्वविषये वार्तिककार भाष्यकारयोः मतभेदः अस्ति। इदानीं वार्तिककारस्य आशयः उच्यते। एकस्य अनेककार्यरूपे विरोधे सत्येव बाधकत्वम् इति वार्तिककारस्य आशयः। तन्मतरीत्या उत्सर्गसमानदेशाः अपवादाः इति न्यायः सिद्ध्यति। धातोः परत्वेन उत्सर्गः अण्प्रत्ययः कर्मण्यण् इत्यनेन प्राप्नोति। तथैव अपवादसूत्रेण आतोनुपसर्गे कः इति कप्रत्ययः परत्वेनैव प्राप्नोति। भाष्यकारस्तु एकस्य युगपत् अनेककार्ययोगरूपविरोधं विनापि कार्यसंभावनायामपि बाध्यबाधकभावं स्वीकरोति। अतएव भाष्यकाररीत्या भवेत् इत्यत्र विधिलिङ् लकारे भव यात् तु इति स्थिते भव यास् तु इति स्थिते अतो दीर्घो ययि इत्यनेन दीर्घ प्राप्नोति, अतो येयः इत्यनेन इयादेशश्च प्राप्नोति इति बाध्यबाधकभावम् आशङ्क्य परमपि दीर्घं बाधित्वा इयादेशः इति निर्णीतः। अत्र दीर्घः धातोः, इयादेशः यासुडवयवस्य या इत्यस्य। अतः वार्तिककाररीत्या बाध्यबाधकभावः अत्र वक्तुं न शक्यते। एवमेव ऊर्णुनावा इत्यत्र द्वितीयस्य एकाचः द्वित्वं, प्रथमस्य एकाचः द्वित्वं, प्रथमस्य एकाचः द्वित्वं बाधते। इत्थम् उत्सर्गसमानदेशाः अपवादाः इति न्यायः वार्तिककाररीत्या फलति। विना विरोधं बाधकत्वं वक्तुं शक्यते इति भाष्यकाराणाम् आशयः। पूर्वम् उपपादित एव। भाष्यकारस्य आशयः एवं कैयटेन समर्थितः। युष्माकाद्यादेशविधानज्ञापितत्वात् अयं न्यायः शास्त्रे अत्र स्वीक्रियते। तर्हि पूर्वोक्तेषु भवेत् ऊर्णुनावा इत्यत्र कथम् इति चेत् उच्यते
धर्भिग्राहकमानात् कश्चित् संकोचः क्रियते। उत्सर्गशास्त्रस्य प्रवृत्तौ यावदपेक्षते तत्सर्वं यदि अपवादशास्त्रस्यापि प्रवृत्तौ अपेक्षते तत्रैव उत्सर्गसमानदेशाः अपवादाः इति न्यायः प्रवर्तते इति। भिन्नापेक्षत्वेन पूर्वोक्तेषु स्थलेषु अयं न्यायः न प्रवर्तते। अतः मपर्यन्तानुवृत्तेः ज्ञापकता स्वीकारे न कापि अनुपपत्तिः। मपर्यन्तानुवृत्तिसहितस्य सम्पूर्णसूत्रस्य ज्ञापकता प्रतिपादक भाष्यप्रामाण्यात् तस्मिन्नणि च युष्माकास्माकौ इति सूत्रेण युष्माकाद्यादेशविधानाच्च उत्सर्गसमानदेशाः अपवादाः इति न्यायः शास्त्रे स्वीक्रियते। एवञ्च उत्सर्गसमानदेशाः अपवादाः इति न्यायः शास्त्रे स्वीक्रियते इति निश्चितः। अतः त्वया कृतं त्वत्कृतम् इत्यत्र मपर्यन्तस्य त्वादेशार्थं कृता मपर्यन्तानुवृत्तिः व्यर्था भविष्यति। आन्तरङ्गत्वात् मपर्यन्तस्य त्वमावेकवचने इच्छनेनेव त्वादेशे रूपसिद्धेः। अतः मपर्यन्तानुवृत्तिः व्यर्था सति आन्तरङ्गानविदीन् बहिरङ्गो लुग्बाधते इति परिभाषां ज्ञापयति। ज्ञापितायां तु अस्यां परिभाषायाम् आदौ अन्तरङ्गत्वात् लुक् प्रवर्तते। तदा विभक्तिपरकत्वाभावात् तवाद्यादेशानां प्रसक्त्यभावेन उत्सर्गसमानदेशापवादा इति न्यायस्य प्राप्तेरभावेन त्वमयोः अनेकाल्त्वेन सर्वादेशत्वेन प्राप्नुतः। तद्वारणार्थं मपर्यन्तानुवृत्तिः स्वांसे चरितार्था भवति।